इन्द्रो व्रजस्वाः स्वस्ति ने पूषा विश्ववेदाः स्वस्ति निस्तारिष्टो अरिष्टने स्वस्ति नो बृहस्पतिर्ददातु। ॐ पय पृथिव्यां पयोखधीषु पयोदवन्तक्षे पयोद वैश्वते प्रदेशन्तु मह्यम। ॐ विष्णुराराटमसि विष्णु सन्पत्रस्तसूरसि विष्णु द्रवेशि वैष्णवे स्वाहा। ॐ अग्निदेवता वातो देव सूर्यो देवता चन्द्रमा देवता वसवौ देवता आदित्यो देवता रुद्रौ देवता। ॐ विश्वदेव देवता वर्णौ देवता। ॐ दौहौ शान्ति पृथिवी शान्तिरापे शान्ति वनस्पतये शान्ति विश्वे देव शान्ति ब्रह्म शान्ति सर्वं शान्ति शान्तिरेव शान्ति शान्तिरेव शान्तिर्भवतु। ॐ विश्वानि देव सवतर दुर्गानि पराशव यत्र वदं तन्ने आसु वह मनोजुजुस्तामादिश बृहस्पतिर्नो द्रष्टम् विश्वदेवा यमाधेयन्ताम्। ॐ प्रतिष्ठितः ॐ सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधि शरण्ये त्वं गौरी नारायण नमोस्तुते। रिद्धि बुद्धि सहिता श्रीमन्मागणाधिपतये नमः। व्यायाम स्थापयामि शाबाश। अच्छा है मेरे बेटा, ये हमारा जन्म था। मा विद्या कमलोचन विष्णु विशालाक्षि विद्यां देहि सरस्वतीवान् भवे आयुष्मान भवे प्रज्ञावान् भवे तेजस्वीवान् भवे यशस्वीवान् भवः नमः। ॐ भूर्भुवः स्वः भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। सावते नमः। भूर्भुवः स्वः भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। सरस्वते नमः। ॐ भूर्भुवः स्वः भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ यज्ञोपवीतं परमं पवित्रं प्रजापतं सहजं पुरुषः आयुष्यं यज्ञं प्रति मत्सृभ्यं यज्ञ लगा तीन बार। यज्ञोपवीतमसि यज्ञस्य उपनिहामि। बैठिए से भाव से क्या करें। श्री आसन शोधन मंत्र से मेरु प्रचंड कूर्मो आसन शोधने विनियोग है। दक्षिणा हम देंगे। ओम प्राण आधार समालम आप लगाओ। समालम गंधो नमः समालम गंधो नमः। हाथ साफ करिए। आर्गो नमः आर्गो नमः। आपके लिए पूजा कर रहे हैं, आपकी स्वस्थ रहेंगे, विद्या बुद्धि सरस्वती धीर और आपकी एकदम फिट रहेंगे। फिट लगाओ, ऐसे हाथ लगाओ, लगाओ ऐसे, ऐसे नहीं ऐसे लगाओ, इसी रखो। बोलो हे पृथ्वी माता, हमारे आसन को, हमारे घर को परम पवित्र शुद्ध करें, हमारी पूजा स्वीकार करें, हमें आशीर्वाद दें, हम अपने घर में सुख शांति पूर्वक निवास करें और सभी विघ्न बाधाओं से हमें दूर करें। नमस्कार करो, करो नमस्कार। ओम या देवी सर्वभूतेषु पृथ्वीरूपेण सा नमस्तस्यै नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु धरारूपेण सा नमस्तस्यै नमस्तस्यै नमो नमः। आशीर्वाद लो ऐसे। ये पृथ्वी माता हमारे आप लाभदायक हो, सुखदायक हो, सभी विघ्न बाधाओं से हमें दूर रखें। अब करो नमस्कार। ओम आराम से बैठो, ऐसे सीधा बैठो। शाबाश, अच्छी है।